Namaskaram. My name is Ramesh Natarajan and you have reached the GRDIS Gurukul Vidyalaya. We are an inclusive team and we specially encourage ladies to chant, including Vedas. अथ द्वादशोऽध्यायः ॐ नमश्चण्डिकायै ॐ नमः चण्डिकायै ॐ नमः चण्डिकायै ॐ देव्युवाच ॐ देव्युवाच ॐ देव्युवाच येभिस्तवैश्च मां नित्यम् येभिस्तवैश्च मां नित्यम् येभिस्तवैश्च मां नित्यम् स्तोष्यते यः समाहितः स्तोष्यते यः समाहितः स्तोष्यते यः समाहितः येभिस्तवैश्च मां नित्यं स्तोष्यते यः समाहितः येभिस्तवैश्च मां नित्यम् स्तोष्यते यः समाहितः येभिस्तवैश्च मां नित्यम् स्तोष्यते यः समाहितः तस्याहं सकलां बाधां तस्याहं सकलां बाधां शमयिष्याम्यसंशयम् शमयिष्याम्यसंशयम् तस्याहं सकलां बाधां शमयिष्याम्यसंशयम् तस्याहं सकलां बाधां शमयिष्याम्यसंशयम् तस्याहं सकलां बाधां शमयिष्याम्यसंशयम् मधुकैटभनाशं च मधुकैटभनाशं च महिषासुरघातनम् Dear friends, very recently we have brought out our Durga Saptasiddhi book. We have published this in 6 languages. This is in Sanskrit and I'll also show to you in Telugu, in Tamil, in Malayalam, Kannadam and English. These 700 shlokas of Durga Saptasiddhi are as per Guptavati, the magnum opus of Sri Bhaskara Raya. These books are available in Amazon, India, and if you are living in North America or anywhere else, you can always get someone to deliver it to you, buy it and post it to you.